अभिवादये अहमस्मि गवीषद्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी ईरान देशस्य राष्ट्रपतिना सह दूरवाण्या कृतवान् संवादम्। पश्चिमैशिया क्षेत्रे स्थायी शान्तिविषयिणी अभवत् चर्चा। प्रधानमन्त्रिणा मोदिना उक्तं संवादेन उत कूटनीत्या एव करणीयं समाधानम्। अद्य प्रभृति विकसित भारतं जी इति योजना समग्रे देशे भवेत् समारब्धा। प्रायः वर्षदशकद्वयपुरातनायाः मनरेगा इत्येतस्याः स्थानं स्वीकुर्यात् एषा योजना। सपादैकशतं दिनानां वृत्तिपरा प्रत्याभूतिः अनया निर्धारिता। जापान देशस्य प्रधानमन्त्रिपदासीना सनाए ताकैची इत्येषा अद्य प्रभृति त्रिदिवसीयायां भारतयात्रायां षोडशे भारत जापान वार्षिक शिखर सम्मेलने कुर्यात् असौ सहभागितां। द्विपक्षीय सहयोगार्थं विभिन्न पक्षेषु भविष्यति चर्चा। संयुक्त राज्य अमेरिका ईरान देशयोः मिथः शान्तिवार्तायां संकटस्थितिः। ईरान देशस्य कथनं यत् युद्धविराम सहमति समयः अस्पष्टः। संयुक्त राज्य अमेरिका प्रतिनिधिमण्डलेन सह वार्तार्थं निराकृतम्। किलियन एम्बाप्पे इत्याख्यस्य पदकन्दुकक्रीडकस्य द्विगोलकानां साहाय्येन फ्रांस दलेन फीफा विश्वचषक प्रतियोगितायाः अन्तिमे षोडश समूहे अर्जितं स्थानं। स्वीडन दलं 3-0 इति गोलकैः पराभूतम्। तत्रैव ऐवरी कोस्ट इति दलं पराजित्य नॉर्वे दलम् अपि प्रागुपान्त्यचक्रे अर्जितवत् स्थानम्। प्रधानमंत्री नरेन्द्र मोदी ईरान देशस्य राष्ट्रपतिना डॉक्टर मसूद पेजेशकियन इत्यनेन सह दूरवाण्या संवादं कृतवान्। उभयोः संवादे पश्चिमैशिया क्षेत्रे स्थायी शान्तिविषयिणी चर्चा समभवत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना एतस्मिन् क्रमे उक्तं यत् संवादेन उत कूटनीत्या एव समाधानं वस्तुतः करणीयम्। अवधातव्यमस्ति यत् ईरान संयुक्तराज्य अमेरिका शान्तिसन्धेः परम् उभयोः नेत्रोः इयं प्रथमा वार्ता समभवत्। जापान देशस्य प्रधानमन्त्रिपदासीना सनाए ताकैची इत्येषा षोडशे भारत जापान वार्षिक शिखर सम्मेलने प्रतिभागितां कर्तुम् अद्य त्रिदिवसीययात्रयै नवदिल्लीं प्राप्नुयात्। एतदवधौ प्रधानमन्त्रिणं नरेन्द्र मोदिनं प्रधानमन्त्रिपदासीनां च ताकैची इत्येताम् अन्तरा द्विपक्षीया वार्ता जायेत। उभौ नेतारौ रणनीतिकार्थिक व्यापार रक्षा वैश्विकप्रकरणेषु सहयोगसंवर्धनस्य समीक्षां करिष्यतः। उपवेशनात् परम् अनेकेषां सन्धिज्ञापनपत्राणाम् आदानप्रदानमपि सम्भवेत्। ताकैची इत्येषा राष्ट्रपतिभवने श्वः औपचारिके स्वागतसमारोहे सम्मिलिता भविष्यति। अथ भारत जापान व्यापारमञ्चमपि असौ सम्बोधयेत्। इयं हि यात्रा तस्याः भारतस्य प्रथमा आधिकारिकी यात्रा अस्ति इति। विकसित भारतं जी इति 25-द्विसहस्राब्दिकः अधिनियमः तत्सम्बद्धा इयं योजना अद्य प्रभृति समस्ते ग्रामीणभारते प्रवर्तयिष्यते। एतस्य राष्ट्रव्यापी कार्यान्वयस्य पूर्वसन्ध्यायां केन्द्रीय ग्रामीणविकासमन्त्री शिवराज सिंह चौहानः उक्तवान् यत् कश्चिदपि अर्हः ग्रामीणश्रमिकः एकं दिनमपि विना कार्यं न तिष्ठेत्। तेन उक्तं यत् पर्याप्तवित्तीयसंसाधनानि उपलब्धानि कारितानि सन्ति। कार्यान्वयन प्रणालयः पूर्णतः सज्जाः सन्ति। प्रचाल्यमानानि कार्याणि विना अवरोधं प्रवृत्तानि एव भवेयुः इति। निर्वाचनायोगेन ह्यः प्रभृति अर्थात् जून मासस्य 30 दिनाङ्कात् SIR इत्यस्य तृतीयचरणस्य अन्तर्गतं कर्णाटक मेघालय महाराष्ट्र झारखण्ड दिल्ली इत्येतेषु स्थानेषु मतदातृसूच्याः संशोधनक्रमः समारब्धः अस्ति। मे मासस्य 12 दिनाङ्कं यावत् एतेषु 5 स्थानेषु आहत्य 19,78,94,740 मतदातारः सन्ति। एतस्मिन् प्रसङ्गे मतदातृसूची अगस्तमासस्य 5 दिने प्रकाशयिष्यते। तदनन्तरं पुनः संशोधयितुं च एकमासात्मकः कालः सेप्टेम्बर् मासस्य 4 दिनाङ्कं यावत् भविष्यति।
सर्वेषामपि निवेदनानां परिष्करणानन्तरम् अक्टोबर् मासस्य 7 दिनाङ्के अन्तिमा मतदातृसूची प्रकाशिता भविष्यति। गहनपुनरीक्षणप्रक्रियायाः अनन्तरं BLO इति स्थानीयाधिकारी परिगणनावेदनपत्रस्य प्रतिद्वयं भवद्भ्यः प्रदास्यति। तयोः प्रत्योः एका प्रतिः स्थानीयाधिकारिणः पार्श्वे अपरा च मतदातृसमीपे भविष्यति। अथ एतेन आवेदनपत्रेण सह किमपि परिचयपत्रम् अन्यं प्रपत्रं वा नैव समर्पणीयमिति। जुलै मासस्य 29 दिनाङ्कं यावत् स्थानीयाधिकारिणः प्रतिगृहं सम्प्राप्य सूचनाप्रपत्राणि प्रदाय विवरणसङ्ग्रहणं करिष्यन्ति। ऑगस्ट मासस्य च 5 दिनाङ्के प्रारूपरूपा प्रथमा सूची प्रकाशयिष्यति। कश्चिदपि मतदाता ऑगस्ट मासस्य 5 दिनाङ्कतः सेप्टेम्बर् मासस्य 4 दिनाङ्कं यावत् स्वीयविवरणे परिष्कारं कारयितुम् अर्हः भविष्यति। अक्टोबर् मासस्य 7 दिनाङ्के अन्तिमा संशुद्धा मतदातृसूची प्रकाशयिष्यते इति। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः दिल्ल्यां FCI 2.0 इति पटलस्य अथ EOCI प्रणाल्याः शुभारम्भं कृतवान्। कर्तव्यभवनस्थितेन गृहमन्त्रालयेन आयोजितस्य कार्यक्रमस्य अवधौ उभयोः पटलयोः शुभारम्भः जातः। कार्यक्रमावधौ भारतीयखाद्यनिगमस्य वरिष्ठाधिकारिणः उपस्थिताः आसन्। कार्यक्रमे केन्द्रीय गृहमन्त्री पटलगतलाभान् अपि तत्र विज्ञापितवान्। केन्द्रीय स्वास्थ्य मंत्री JP नड्डा नवदिल्ली स्थितस्य ILBS इत्यस्य 10मे दीक्षान्तसमारोहे मुख्यातिथित्वेन उपस्थितः अभवत्। संस्थानस्य उपलब्धीन् प्रशंसन् असौ उक्तवान् यत् एतत् संस्थानं देशे एव न अपितु विश्वे अपि भारतं भासयति। स्वास्थ्यमन्त्री स्वसम्बोधने देशस्य स्वास्थ्यतन्त्रीयविस्तारस्य अपि उल्लेखं विहितवान्। तेन उक्तं यत् 20 शताब्दस्य अन्तं यावत् देशे मात्रम् एकमेव एम्स् चिकित्सालयः आसीत्, किन्तु अद्य प्रधानमन्त्री मोदिनः नेतृत्वे एषां संख्या संवर्ध्य 23 अभवत् इति। Till the end of the 20th century, we had only one All India Institute of Medical Sciences. It was only in the beginning of the 21st century that Prime Minister Atal Bihari Vajpayee made 6 All India Institute of Medical Sciences. And it was only Narendra Modi ji who made 23 All India Institute of Medical Sciences, that we have to understand. So this is the difference. In half century after independence, you have only one All India Institute of Medical Sciences. And in the next century, in the first 25 years, you have 23 All India Institute of Medical Sciences. So this is brought by the policy makers that we have to understand. पवित्रायाः अमरनाथ यात्रायाः पूर्वं जम्मू कश्मीरस्य पहलगाम स्थिते न्यूनवान बेस कैम्प इत्यत्र सुरक्षा दृढीकृता अस्ति। 57 दिनानि यावत् आयोज्यमाना एषा वार्षिकी यात्रा जुलाई मासस्य 3 दिनाङ्कात् अर्थात् परश्वः प्रभृति समारप्स्यते। CRPF कमाण्डेण्ट् 116 बटालियन् इत्यस्य गणस्य राजेशकुमारः विज्ञापितवान् यत् प्रत्येकं वस्तुनः प्रत्येकं च वाहनस्य सम्यक्तया निरीक्षणं क्रियमाणमस्ति। समग्रायाः अन्वीक्षायाः अनन्तरमेव यात्रिणः अग्रिमचरणार्थं प्रेष्यन्ते इति। सबसे पहले जो यात्रीगण आते हैं ये हमारे फ्रिस्किंग पॉइंट पे आते हैं। यहाँ से सारी गाड़ियों से सभी लोगों को उतार करके उनके सारे सामान को एक्सरे बैगेज के माध्यम से गुजारा जाता है। साथ ही साथ CRPF की यहाँ पे बम डिस्पोजल स्क्वाड टीम और डॉग स्क्वाड की टीम्स होती है, मल्टीपल टीम्स होती है, जो कि हर एक सामान का और गाड़ियों की जाँच करती है ताकि पहलगाम शहर में किसी प्रकार का कोई अनुवांछित तत्व यहाँ प्रवेश न कर सके। सभी लोग सामान की जाँच कराने के पश्चात नुनवान बेस कैंप में प्रवेश करते हैं। इन पूरे इसको संचालित करने के लिए CRPF, जम्मू कश्मीर पुलिस और अन्य सुरक्षा बल सभी मुस्तैदी से लगे हुए हैं ताकि किसी प्रकार की कोई अनहोनी न हो पाए। संस्कृत भारती संघटनं संस्कृतस्य प्रचारार्थं विविधान् प्रकल्पान् सञ्चालयति। एतस्मिन्नेव क्रमे संस्कृत भारत्याः प्रचार विभागस्य प्रकल्पः अस्ति संस्कृतचलच्चित्रप्रतियोगितारूपः। प्रतिवर्षम् अन्तर्राष्ट्रीयः संस्कृतलघुचलच्चित्रोत्सवः प्रतियोगितारूपेण संस्कृतभारत्या आयोज्यते। विगतक्रमे 7मः अन्तर्राष्ट्रीयसंस्कृतलघुचलच्चित्रोत्सवः उज्जयिन्याम् आयोजितः आसीत्। ऐषमः च 8मः अन्तर्राष्ट्रीयसंस्कृतलघुचलच्चित्रोत्सवः आयोक्ष्यते। प्रतियोगितार्थं प्रविष्टिप्रेषणार्थम् अन्तिमः दिवसः सेप्टेम्बर् मासस्य 30 दिनाङ्कः अस्ति।
लक्षाधिकरूप्यकाणां पुरस्काराः अत्र जेतुं शक्याः। संस्कृतभारत्याः अखिलभारतीयः प्रचारप्रमुखः श्रीशः देवपुजारीवर्यः एतस्मिन् सन्दर्भे सन्दिष्टवान्। अथ प्रविष्टिप्रेषणार्थम् आमन्त्रणमपि संस्कृतप्रेमिभ्यः प्रदत्तवान्। प्रतियोगिता लघुचलचित्राणां भवति, तेन सह इदानीं रील् निर्माणम् अपि प्रतियोगितायां भवति। संस्कृतभारती .in इति तत्र गत्वा संस्कृत शॉर्ट फिल्म फेस्टिवल इति नाम्ना तत्र क्लिक् करोति चेत् सर्वं नियमावली उद्घाटिता भवति, विवरणं पूर्णम् आगच्छति। ये केऽपि पुरस्कारं प्राप्नुवन्ति तेषां पुरस्कार वितरण कार्यक्रमः जनवरी मासे गुजराते भविष्यति। दिनाङ्काः अनन्तरं सूचिताः भविष्यन्ति। अतः निवेदनमस्ति, अधिकाधिकाः युवानः ये अभिनये रताः मार्गदर्शनं कर्तुम् इच्छन्ति ते सर्वे अस्यां प्रतियोगितायां भागं स्वीकुर्युः। संयुक्त राज्य अमेरिका ईरान देशयोः मिथः शान्तिवार्ताक्रमे सङ्कटस्थितिः परिलक्ष्यमाणा अस्ति। ईरान देशस्य कथनमस्ति यत् युद्धविरामसहमतिसमयः अस्पष्टः अस्ति। एतस्मिन् क्रमे संयुक्त राज्य अमेरिका प्रतिनिधिमण्डलेन सह ईरान देशेन वार्तार्थं निराकृतम् इति अवधानयोग्यः विषयः। भारतीय महिलावर्गीय क्रिकेट दलेन 28-द्विशततमे वर्षे आयोजयिष्यमाणाभ्यः लॉस एंजलिस ओलिम्पिक प्रतियोगितायाः क्रीडाभ्यः स्वस्थानं नियतम्। आईसीसी इति समवायेन पुष्टिः विहिता यत् भारतं समेत्य ऑस्ट्रेलिया, ब्रिटेन, दक्षिणाफ्रीका दलैः अपि ओलिम्पिक क्रीडासु स्थानानि नियतानि सन्ति। भारतीयदलेन 20x20 विश्वचषक प्रतियोगितायां स्वमहाद्वीपे श्रेष्ठप्रदर्शनस्य आधारेण क्रीडनाय अर्हता प्राप्ता अस्ति इति। किलियन एम्बाप्पे इत्याख्यस्य पदकन्दुकक्रीडकस्य 2 गोलकानां साहाय्येन फ्रांस दलेन फीफा विश्वचषक प्रतियोगितायाः अन्तिमे 16 समूहे स्थानम् अर्जितमस्ति। तेन स्वीडन दलं 3-0 इति गोलकैः पराभूतम्। तत्रैव आइवरी कोस्ट इति दलं पराजित्य नॉर्वे दलमपि प्रागुपान्त्यचक्रे स्थानम् अर्जितवत् इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।